आदित्य अष्टकम। जपाकुसुम संकासं कासपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतो अस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाउच्चनसङ्कासं कासपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतो अस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीम तं सूर्यं प्रणमाम्यहम्। यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुम संकासं कास्यपेयं महाद्वितिं तमोहरिं सर्वपापघ्नं पर्णतो अस्मि दिवाकरम्। इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकासं कासपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतो अस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाउच्चनसङ्कासं कासपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतो अस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीम तं सूर्यं प्रणमाम्यहम्। यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुम संकासं कास्यपेयं महाद्वितिं तमोहरिं सर्वपापघ्नं
पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकासं कासपेय महाद्वितम् तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाउच्चन संकासं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीम तं सूर्य प्रणमाम्यहम्। यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुम्। जपाकुसुम संकासं काश्यपेयं महाद्वितिं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकासं काश्यपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाउच्चन संकासं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीम तं सूर्य प्रणमाम्यहम्। यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुम्। जपाकुसुम संकासं काश्यपेयं महाद्वितिं
तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकासं कासपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्य प्रणमाम्यहम्। यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुम संकाशं काश्यपेयं महाद्वितिं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकाशं काश्यपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्य प्रणमाम्यहम्। यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुम संकाशं
कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाउच्चनसङ्कासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुम संकासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाउच्चनसङ्कासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं
जपाकुसुम संकासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकासं कास्यपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाञ्चन संकासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्य प्रणमाम्यहम्। यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुम संकासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुम संकासं कास्यपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाञ्चन संकासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्य प्रणमाम्यहम्। यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां
नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्कासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्कासं कास्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्कासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेय महाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्कासं कास्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः
तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुम संकासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाउच्चन संकासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातं अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुम संकासं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाउच्चन संकासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातं
अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुम संकासं कास्यपेयं महाद्वितीम् तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेय महाद्वितम् तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाउच्चन संकासं कास्यपेयमहाद्वितम् तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्य प्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुम संकासं कास्यपेयं महाद्वितीम् तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकासं कास्यपेय महाद्वितम् तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाउच्चन संकासं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्य प्रणमाम्यहम्
यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुमसङ्काशं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुमसङ्काशं कास्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाञ्चनसङ्काशं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम्। यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं। जपाकुसुमसङ्काशं कास्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। इति आदित्य अष्टकम्। आदित्य अष्टकम्। जपाकुसुमसङ्काशं कास्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते। सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। तप्तकाञ्चनसङ्काशं कास्यपेयमहाद्वितं तमोवरिं सर्वपापघ्नं पर्णतोऽस्मि दिवाकरम्। तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्। योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा
तं सूर्यपर्णाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुम् जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम् जपाकुसुमसङ्काशं काश्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यप्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुम् जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम् जपाकुसुमसङ्काशं काश्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं
नमोदिते महाभीमा तं सूर्यपर्णाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीम् तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकाशं काश्यपेय महाद्वितम् तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितम् तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यप्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीम् तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकाशं काश्यपेय महाद्वितम् तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं
महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यप्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुमसङ्काशं काश्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यप्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुमसङ्काशं काश्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम्
योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यप्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम् जपाकुसुम संकाशं काश्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यप्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम् जपाकुसुम संकाशं काश्यपेयमहाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणम् रक्तस्थं चित्तरूपं च
तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्। आदित्य अष्टकम् जपाकुसुम संकाशं काश्यपेय महाद्वितं तमोहरि सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् नमः सूर्याय शान्ताय सर्वरोगनिवारिणे आयुरारोग्यमैश्वर्यं देहि मे जगतां पते सप्तास्वररथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् तप्तकाञ्चनसङ्काशं काश्यपेयमहाद्वितं तमोहरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् तिमिरोरिं महाज्वालं देहिनां कर्मसाक्षिणं रक्तस्थं चित्तरूपं च तं सूर्यं प्रणमाम्यहम् योजयन्तं जगत् सर्वं महाशक्तिं महाद्वितं नमोदिते महाभीमा तं सूर्यं प्रणमाम्यहम् यस्य किरणसङ्घातम् अस्तां याति युगक्षयः तमहं सर्वलोकानां नाथं वन्दे रविं प्रभुं जपाकुसुमसङ्काशं काश्यपेयं महाद्वितीं तमोवरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम् इति आदित्य अष्टकम्।